श्री श्रीगुरुभ्यो नमः महाविष्णोष्टोत्तरशतनामावलिं ॐ विष्णवे नमः ॐ लक्ष्मीपतये नमः ॐ कृष्णाय नमः ॐ वैकुण्ठाय नमः गरुडध्वजाय नमः ओं परब्रह्मणे नमः वं नमः वं वासुदेवायनमः नमः त्रिविक्रमायनमः वं नमः वं मधुरिपवे नमः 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 सनातनाय नारायणाय नमः दार्क्ष्यवाहनायनमः पद्मनाभाय नमः वं ऋषिकेशाय नमः पद्मनाभाजनमः सुधाप्रदाय नमः वं माधवाय नमः माधवायनमः पुण्डरीकाक्षाय नमः वं स्थितिकर्त्रे नमः ॐ परात्परा नमः ॐ मनमालिने नमः ॐ यज्ञरूपाय नमः ॐ चक्रपाणये नमः ॐ गदाधराय नमः ॐ नमः वं केशवाय नमः हंसायनमः हंसाय नमः वं हरजे नमः हरये नमः गोविन्दायनमः गोविन्दाय नमः त्वं ब्रह्मजनकाय नमः श्रीधरायनमः वं नमः वं श्रीधराय नमः कामजनकाय नमः नमः चतुर्भुजाय नमः यमः ॐ नमः ॐ श्रीमते नमः वं शार्ङ्गबाणये नमः जनार्दनाय नमः पीताम्बरधराय नमः जनार्दनायनमः देवाय नमः वं सूर्यचन्द्रविलोचनाय नमः सूर्यचन्द्रविलोचनायनमः मत्स्यरूपाय नमः वं कूर्मतनवे नमः वं नमः वं दृकेसरिणे नमः वं वामनाय नमः भार्गवाय नमः वं रामाय नमः वं बलिने नमः वं कल्किने नमः ॐ हयाननायनमः नमः विश्वम्भरायनम वं नमः वं श्रीकराय नमः वं कपिलायनमः वं दुर्वायनमः वं दत्तात्रेयायनमः वमच्युतायनमः मनन्दायनमः ॐ मुकुन्दायनमः वों दधिवामनायनमः वं धन्वन्तरयनमः ॐ श्रीनिवासयनमः वं प्रद्युम्नायनमः वों पुरुषोत्तमा जनम वं नमः ओम मुरारातज नम ओम अधोक्षजाज नम ओम ऋषभाज नम मोहिनी रूपधारिणे नम ओं संकर्षणाज नम ओं पृथ्वे नम ओं क्षीराबिषाजिने नम ओं भूतात्मने नम ओम अनिद्धाय नम ओं भक्तवत्सलाय नम त्वं भूतभावनाय नमः वं श्वेताद्वीपसुतावास्तव्याय नमः सनकादिमुनिध्येयाय नमः ॐ भगवते नमः नमः त्वं शङ्करप्रियायनमः नमः नीलाकान्तायनमः त्वं नमः त्वं वेदात्मने नमः ॐ बाधरायणाय नमः त्वं भागीरथिजन्मभूमिपादपद्माय नमः त्वं सतां प्रभवे नमः ॐ सभुवे नमः त्वं विभुवे नमः त्वं घनश्यामाय नमः त्वं जगत्कारणा जनमः त्वम् नमः त्वं बुद्धावताराय नमः त्वं शान्तात्मने नमः त्वं लीलामानुषविग्रहायनमः त्वं नमः त्वं विराड्रूपा नमः त्वं भूतभव्यभवत्प्रभवे नमः त्वम् आदिदेवा जनमः त्वं देवदेवा जनमः त्वं प्रह्लादपरिपालका जनमः ॐ श्रीमहाविष्णवे नमः महाविष्णु अष्टोत्तरशतदिव्यनामावलिं सम्पूर्णम्